विन्देयं गावष्टं पुरुषानहम् अश्वपूर्वां रथमध्यां मस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्महादेवी सुदताम् तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिवावक्वये श्रियम् चन्द्रां प्रभासानदसा चलन्तीं श्रियं लोके देवदशावतारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्वेददां तारणे आदित्यवर्णे तपसो जिजातो वनस्पतिस्तवा वृक्षोदमिल्ला तस्य फलानि तपसा तमृन्दमायां दराजाश्च भाग्या लक्ष्मी उभयतमां देव जगः कीर्तिश्चमणिना सह ग्रातर्बोधशिराशेषिं ददातु मे कृत्तिवासामलां तीर्थामलक्ष्मीदानां गाभ्यो वक्मयेष्यं मनसक्कममागोचं वाचः सत्यमधीमहि पशूनां रूपमन्यस्यामि श्रीयतां यतः कर्दमेन प्रजाभूतामैदं भवकर्दम श्रियं वासय मे कुले मातरं बद्धमालिनीम् आपश्चिदं दधिज्ञानी चक्रे रमणे गृहे निजदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं मृत्युं सुवर्णां मे ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहाम् आर्द्रां पुष्करणीं मृत्युं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहाम् महावाजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावोदास्योश्वान् विन्देयं पुरुषानहम् यस्य क्षिप्रयदा भूत्वा जहियाराज्यमन्नहम् श्रियः पञ्चदः श्रीकामः जपेद अश्वत्थानुकुम्भैः नित्यं सा पद्महस्ता ममोदके सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते अरुणकमलसुन्दा रुद्रजः पुञ्जवर्णा करकमलसुकेताभिषिग्माम्बुजाता मणिमुकुटचित्रालङ्कृति पद्ममाला भवतु भुवनमाता नन्दनं श्री श्रीनः सहस्राशीर्षा पुरुषः सहस्राक्षा सहस्राभार सभूमिं विश्चलो रुद्राक्षा विश्चदशाकुलम् पुरुष एवेदं सर्वं यत्रोदं यच्चरव्यम् गामृतत्तच्छेयान यतन्नेन गिरोहते एतावानच्च महिमातोज्जायान् त्रिपुरुषः आराच्च विच्चा भूतानि त्रिपादस्यामृतं दे त्रिपादोर्धबुद्धि पुरुषपादो श्रेयवत्मनः ततो विच्छञ्जक्कामशासननसने अभि तस्माद्धिराणा जायत विधाजोऽवति पुरुषः स जातो वक्त्यारिच्च वच्चात्पोमिमतो पुरः यत्पुरुषेण पिता देवायज्ञमतन्नद वसन्तो अस्य शीताज्यं ग्रीष्मयज्ञशरद्धवे तैयज्ञं वैसि प्रोक्षं गुरोजं जातमग्रतः तेन देवायजन्तसाज्यारुषायच्चये तस्माद्यज्ञासुरोधं सदाज्यं पशून्दान् चक्रे वायव्यानारण्यान् गाम्याच्चये तस्माद्यज्ञा
चन्द्रमामनसो जातचक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुराजायत नाभ्याचीदन्तरिक्षं चैत्नोऽद्यो समावर्तत अध्याम्बोमिति च स्तोत्रान्तरा लोकामाकल्पयन् सप्ताश्चासन्वैतेऽस्ति सप्तः सवितकृताः देवा यद्यज्ञन्दन् मानाबद्धन् परोजं पशुम् यज्ञेन यज्ञमायजन्त देवास्तानिर्माणप्रथमान्यासन् ते अनागं महिमानसजन्त यत्र पूर्वे साध्यान्ति देवाः वरुणः शन्नो भवत्तर्यमान् शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वाय त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि तन्नामं सत्यं वदिष्यामि तन्मामवच तद्भक्ताय मवच अवतु माम् अवतु भक्ताम् ॐ शान्ति शान्ति शान्तिः शीक्षाम्याख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्धानः इत्युक्तश्चेक्षाध्यायः सह नो यशः सह नो ब्रह्मवर्चसम् अथातसंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् रामः इत्याचक्षते अथाधिलोकम् सुप्रतापेक्षिते चैतरे चाचितम् अप्रदार्योरदं यद्गुणं निर्मलं सप्रकाशाजरानन्दरूपं परं श्रीनयामो वासुदेवं देवतामण्डलाचन्द्रमण्डलम्
कालं प्रकाशाजरानन्दरूपं क्रीडयामो वासुदेवं देवतामण्डलामण्डलम् अत्ययो यस्य केनापि न क्वापि सत्ययो यद्गुणे सोत्तमानम्बर सत्यसङ्कल्पये को वरेण्योऽवति मत्यनो मे सदा वेदवादोदित क्रीडयामो वासुदेवं देवतामण्डलम् पश्यतां दुःखसन्ताननिर्मूलनं दृश्यतां नित्यते चास्तितं पश्यतां दूरं सर्वदाप्यात्मकं पश्यतां स्वेच्छया सज्जने स्वागतं क्रीडयामो वासुदेवं देवतामण्डलम् अग्रजं यस्य सदाजमाख्याकृतिं विग्रहो यस्य सर्वे गुणा एव हि उग्राच्योऽपि यस्यात्मजात्मजा तद्ग्रहीतः सदा यः परं दैवतं क्रीडयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अच्युतो यो गुणे नित्यमेवाखिले प्रच्युतो शेषतो ते सदा पूजितः उच्यते सर्ववेदोर्वादेरज त्वच्युतो ब्रह्मरुद्रेन्द्रपूजै सदा क्रीडयामो वासुदेवं देवतामण्डलम् क्रीडयामो वासुदेवं देवतामण्डलम्
पृथिवीर्वपर्वतायिने विश्वमिदं जगद्रभो राजा विधायम् कृपन्ते राजा वरुणो ध्रुवं देवो बृहस्पति वृन्दैन्दत्ता कीर्तनाक्षुन्नायनमानवम् यो न पिता च पिता यो हि दाता यो देवादानमदाजे काजे पतन्तं दक्षं भवानायन्द्रन्यासवती नमनेन मणिमहीरा ओ ब्राह्मणेभ्यो सर्वस्वनित्यं लोकासमस्तासुखिनो भवन्तु काले वर्षवर्जन्य पृथिवी सस्यशालिनी देशोऽयं गोमरहिता सज्जनानुनिर्भया अभद्राभद्रणः सन्दोभद्रणः सन्दोभद्रणः अजरासुरः सन्तो जीवन्तो शरदां शतम् ॐ मतो देवावन्दनो यज्ञोपवित्तमयक्रमे पृथिव्यासुद्धदामयमयं वक्रमदेयेत्वामीरता आनत्रजमयामानत्रजित्राजादित्यं भगं वरमक्येत्याः भगप्रणेतर्भगत्याराधवगेयाङ्गेयमुदावदन् भगप्रणोजने गोभिरत्तेन भगप्रणमन्दस्य उदेदाने भगवन्दन्यामोदाप्रावित्तोलमध्ये अह्नः अतो नीता भगवन्तो यच्चयं देवानागमदौजाः भगानेव वदामानत्वेन मात्रेण भयं भगवन्दन्यान् तन्वारणर्वैज्यो हविजो भगवरेतावामेह समत्तरायोजदोऽनमन्तरिक्रामे वजुदाये पदाय अर्वाजीनं माधविनं भगन्नारामिवात्मा वाजिनावाहन्तो अश्वावदेवायर्नवजागवादेवादे तदा मुच्चन्तो भद्राः कृतमद्रावित्परप्रवेदाक्ष्यम्यमादग्धोत्तेभेत्तदानहवन् भवतु सहनो भुनक्तु सह वीरङ्गरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ मतपुरुषो अविनारायणो कामयत प्रजा सृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च